स्वामी राजाधिराजाय भस्साहिने नमे वयं वै श्रवणाय कुर्महे समय कामं कामकायमेश्वं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम तत्ब्रह्मा ओम तदायः ओम तदात्मा ओम तत्सत्यं ओम तत्सर्वं ओम तत्क्रोन्नरः अन्तश्चरितबोधेषु भायं विश्वमूर्तेषु त्वं यज्ञस्मत्कार समन्द्रस्तकं रुद्रस्त्वं विष्णुत्वं ब्रह्मस्त्वं प्रजापतिः त्वं तथा ज्योतिरसंवृत ब्रह्मं भूतस्वराम् ईशानः सर्वविज्ञानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्म शिवो मे अस्तु सदा शिवो ज्योतिरापः पृथिवी विश्वस्य धारणे यत्परं ब्रह्म सर्वत्र विश्वस्य यातनं महत् सूक्ष्मात् सूक्ष्मतरं नित्यं तत्त्वमेव त्वमेव तत्त्व जाग्रत् स्वप्न सुषुप्त्यादि प्रपञ्चं यत्र काचते तद्ब्रह्मामिति ज्ञात्वा सर्वबन्धे प्रमुच्यते यो वेदादौ सर्वः प्रोक्तो वेदान्ते प्रतिष्ठतः तस्य प्रज्ञुतधीनश्च यः परसमहेश्वरः दृष्टदर्शन दृश्यानां विरामो यत्र बालवेत् दुष्टं तत्रैव कर्तव्या नानासाग्रवलोकने अन्तः पूर्णं बहिः पूर्णं पूर्णकुम्भायिवाम्बसे अन्तः शून्यं बहिः शून्यं शून्यकुम्भायिवाम्बरे ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्म शिवो मे अस्तु सदाशिवो वाक्पूर्णं सहनाप्यायं भद्रं कर्णेवरेव च पञ्चशान्ति पठेद्ध्यादो पठेद्वाक्यानन्तरं स्वामी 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 స్వామి శరణం అవి ఒక్కొక్కరు వచ్చి స్వామి మీ మనసులో ఉన్నటువంటి ఆ కోరిక స్వామివారికి అప్పచెప్పండి తప్పనిసరిగా స్వామివారికి మీ కోరికలో ధర్మం